श्रीकालभैरवाष्टकम् देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथकालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। श्रीमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्टूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः
पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतिं श्रियमाप्नोति ह्यपरो धनदो युवा। श्रीहनुमतिस्तोत्रम्। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणस्य कुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय ह्याकाशोदरगामिने वनपालशिरश्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। ऋच्छवानरवीरौघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याघ्रौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च
जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसंप्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तार्क्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्धयस्तत्करे स्थिताः देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष
मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्टूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणस्य कुलच्छेदकारिणे ते नमो नमः मेघनादमखध्वंसकारिणे ते नमो नमः अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय ह्याकाशोदरगामिने वनपालशिरश्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः ऋच्छवानरवीरौघ प्राणदाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहार
संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठात् भयं नहि। दिव्ये भूतभये व्याघ्रौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसंप्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामान् वाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तार्क्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्धयस्तत्करे स्थिताः देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य
धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्टूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणस्य कुलच्छेदकारिणे ते नमो नमः मेघनादमखध्वंसकारिणे ते नमो नमः अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय ह्याकाशोदरगामिने वनपालशिरश्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः ऋच्छवानरवीरौघ प्राणदाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने करालशैलशस्त्राय द्रुमशस्त्राय ते नमः बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने
कृत्याक्षतव्यथघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभये व्याघ्रौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसंप्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामान् अवाप्नोति नात्र कार्या विचारणा विभीषणकृतं स्तोत्रं तार्क्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्धयस्तत्करे स्थिताः देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथकालभैरवं भजे भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथकालभैरवं भजे शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथकालभैरवं भजे भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वडन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथकालभैरवं भजे धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथकालभैरवं भजे रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथकालभैरवं भजे अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथकालभैरवं भजे भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथकालभैरवं भजे कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः
लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये ह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुरारर्घ्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्टूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणस्य कुलच्छेदकारिणे ते नमो नमः मेघनादमखध्वंसकारिणे ते नमो नमः अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय ह्याकाशोदरगामिने वनपालशिरश्छेद लङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्त्रे च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्ति घातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः ऋच्छवानरवीरौघ प्राणदाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रिपुमायाविनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतवधार्थिने
करालशैलशस्त्राय द्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गमाय सर्वाय वज्रदेहाय ते नमः। कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय शतचन्द्रोदयात्मने कृत्याक्षतव्यथघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुबुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भ कारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महार्णवशिलाबद्ध सेतुबन्धाय ते नमः। वादे विवादे संग्रामे भये घोरे महावने सिंहव्याघ्रादिचौरेभ्यः स्तोत्रपाठाद् भयं नहि। दिव्ये भूतभये व्याघ्रौ विषे स्थावरजङ्गमे राजशस्त्रभये चोग्रे तथा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठेत् स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमत्स्तव पाठतः। सर्वदा वै त्रिकालं च पठनीयमिदं स्तवम् सर्वान् कामान् अवाप्नोति नात्र कार्या विचारणा। विभीषणकृतं स्तोत्रं तार्क्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्धयस्तत्करे स्थिताः। इति श्रीसुदर्शनसंहितायां विभीषणगरुडसंवादे विभीषणप्रोक्तं हनुमत्स्तोत्रं सम्पूर्णम्।